संस्कृत भाषा शिक्षण में आप सबका स्वागत है। नमो नमः। नमो नमः। केचन प्रश्नार्थकाः सन्ति, तत्र सप्त प्रसिद्धाः सन्ति। यथा किं वदन्तु, कुत्र, कति, कदा, कुतः, कथं, किमर्थं, अहम् इदानीम् उत्तरं वदामि। भवन्तः सर्वेपि एतेषाम् अर्थं जानन्ति। अहम् उत्तरं वदामि, भवन्तः प्रश्नं पृच्छन्तु। यथा रामः पुस्तकं पठति, रामः गीता पुस्तकं पठति, लता जलं पिबति, तत् कृष्णफलकं, तत् किं? पुनः वदन्तु। दण्डदीपः तत्र अस्ति, लक्नो उत्तरप्रदेशे अस्ति, मथुरा उत्तरप्रदेशे अस्ति, लालबाग बेंगलुरु नगरे अस्ति, अधिकारी कार्यालये अस्ति, जनः गृहे अस्ति। समीचीनम्। अत्र 9 बालकाः सन्ति। प्रश्नं कुर्वन्तु। 10 दण्डदीपाः सन्ति। मार्गे 9 वाहनानि गच्छन्ति। मम समीपे 10 पुस्तकानि सन्ति। भवत्याः समीपे उत्तमम्। सूर्योदयः प्रातःकाले भवति, सूर्यास्तः सायंकाले भवति। रामलालः प्रातःकाले कार्यालयं गच्छति, रमेशः 10 वादने विद्यालयं गच्छति। रमेशः कदा विद्यालयं गच्छति? सुधा सायंकाले नृत्याभ्यासं करोति। समीचीनम्। मित्रं विदेशतः आगच्छति, बन्धुः लक्नोतः आगच्छति, सखी चेन्नईतः आगच्छति, गंगा हिमालयतः प्रवहति, प्रकाशः दण्डदीपतः आगच्छति, शिक्षणम् उत्तमम् अस्ति, आरोग्यं समीचीनम् अस्ति, स्वास्थ्यम् उत्तमम् अस्ति, स्वास्थ्यं कथमस्ति? अनिता पठनार्थं विद्यालयं गच्छति। पुनः वदन्तु। राधाकृष्णः औषधार्थं चिकित्सालयं गच्छति। रमा पठनार्थं ग्रन्थालयं गच्छति। सा
आनन्दार्थं नृत्यति। गृहिणी भोजनार्थं पाकशालां गच्छति। उत्तमम्। भवन्तः एतेषाम् अर्थं सम्यक् ज्ञातवन्तः। इदानीं भवन्तः मां प्रश्नं पृच्छन्तु, अहम् उत्तरं वदामि। भवत्याः स्वास्थ्यं कथम् अस्ति? मम स्वास्थ्यम् उत्तमम् अस्ति। भवती कुत्र वसति? अहं गिरिनगरे वसामि। भवती कदा पाकं करोति? अहम् 11 वादने पाकं करोमि। भवती कुतः मोदकम् आनयति? अहम् आपणतः मोदकम् आनयामि। भवती किं वदति? अहं वाक्यं वदामि। भवत्याः गृहे कति जनाः सन्ति? मम गृहे 4 जनाः सन्ति। भवती किमर्थं पठति? अहं ज्ञानार्थं पठामि। इदानीं भवत्सु एकः आगच्छतु। अनन्तरं भवन्तः सर्वे तं प्रश्नं पृच्छन्तु। बसवराज उत्तिष्ठतु। भवान् आगच्छतु। इदानीं भवन्तः प्रश्नं पृच्छन्तु, सः उत्तरं वदति। भवान् कदा निद्रां करोमि? न भवान् कदा निद्रां करोति? पुनः पृच्छतु। भवान् कदा निद्रां करोति? अहं 10 वादने निद्रां करोमि। भवतः गृहे कति जनाः सन्ति? मम गृहे 10 जनाः सन्ति। भवती कुतः आगतवती? भवान् कुतः आगच्छति? भवान् कुतः आगच्छति? अहं मैसूरुतः आगच्छामि। मैसूरुतः वदतु। अहं मैसूरुतः आगच्छामि। भवान् किं खादति? अहं लड्डुकं खादामि। भवतः अध्ययनं कथं प्रचलति? मम अध्ययनं सम्यक् प्रचलति। भवान् किमर्थं गीतं गायति? अहम् आनन्दार्थं गीतं गायामि। भवान् कुत्र वसति? अहं मैसूरुनगरे वसामि। उत्तमम्। किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थम, ये सब प्रश्नार्थक शब्द हैं। इन शब्दों का प्रयोग करके हम अनेक प्रश्नों का निर्माण कर सकते हैं। मंजुनाथ उत्तिष्ठतु। आगच्छतु। गच्छतु। मंजुनाथः गच्छति। मंजुनाथः गच्छति। ओ, गृहं गतवान्। मंजुनाथः गतवान्। मंजुनाथः गतवान्। मंजुनाथ आगच्छतु। मंजुनाथः न गतवान्, मंजुनाथः आगतवान्। मंजुनाथः आगतवान्। उपविशतु। मंजुनाथः उपविष्टवान्। मंजुनाथः उपविष्टवान्। उपविशति। उपविष्टवान्। गच्छति। गतवान्। पठति। पठितवान्। पठितवान्। लिखति। करोति। कृतवान्। जलं पिबतु। वेदवती जलं पीतवती। वेदवती जलं पीतवती। अंबिके उत्तिष्ठतु। आगच्छतु। रामः लिखतु।
अंबिका लिखति। अंबिका लिखितवती। अंबिका लिखितवती। गच्छतु। उपविशतु। गच्छति गतवती। गच्छति गतवती। आगच्छति आगतवती। लिखति लिखितवती। मंजुनाथः गतवान्। मंजुनाथः गतवान्। अंबिका आगतवती। अंबिका आगतवती। अंबिका गतवती। अंबिका गतवती। गतवान् गतवती। बालकः गतवान्। बालिका गतवती। बालकः पठितवान्। बालिका पठितवती। बालकः क्रीडितवान्। बालिका क्रीडितवती। बालकः उक्तवान्। बालिका उक्तवती। बालकः पृष्टवान्। बालिका पृष्टवती। बालकः स्थापितवान्। बालिका स्थापितवती। अहं पाठं कृतवती। भवान् किं कृतवान्? अहं भोजनं कृतवान्। अहं पाठं पठितवान्। उत्तमम्। अहं चायं पीतवती। अहं ध्यानं कृतवती। अहं पाकं कृतवती। उत्तमम्। इदानीम् एकम् अभ्यासं कुर्मः। अहं पाठं पठामि इति अहं वदामि। भवत्सु कश्चित् अहं पाठं पठितवान् वदति। भवतीषु काचित् अहं पाठं पठितवती इति वदति। उदाहरणम्। अहं वाक्यं वदामि। अहं वाक्यम् उक्तवान्। अहं वाक्यम् उक्तवती। समीचीनम्। अहं ग्रामं गच्छामि। अहं ग्रामं गतवान्। उत्तमम्। अहं काव्यं लिखामि। अहं काव्यं लिखितवान्। उत्तमम्। अहं काव्यं लिखितवती। अहं चौर्यं करोमि। अहं चौर्यं कृतवान्। उत्तमम्। अहं चौर्यं कृतवती। गतवान, आगतवान, उपविष्टवान, ये सब भूतकालार्थक कृदंत है। लंग लकारार्थक क्रियापदों के स्थान पर इनका प्रयोग किया जाता है। इन कृदंतों का प्रयोग करते समय पुल्लिंग पदों के आगे वान तथा स्त्रीलिंग पदों के आगे वती जोड़ेंगे। अहं गच्छामि। अहं अद्य गच्छामि। श्वः गमिष्यामि। श्वः गमिष्यामि। गच्छामि गमिष्यामि। अहं पठामि। अद्य पठामि। पठिष्यामि। श्वः पठिष्यामि। पठामि पठिष्यामि। गच्छामि गमिष्यामि। पिबामि पास्यामि। पिबामि पास्यामि। क्रीडामि क्रीडिष्यामि। वदामि वदिष्यामि। लिखामि लिखिष्यामि। लेखिष्यामि। वदन्तु। लेखिष्यामि। अहं श्वः काव्यं लेखिष्यामि। अहं श्वः चेन्नैनगरं गमिष्यामि। अहं श्वः दूरदर्शनं द्रक्ष्यामि। द्रक्ष्यामि। पश्यामि द्रक्ष्यामि। वदन्तु। द्रक्ष्यामि। अहं गमिष्यामि। मंजुनाथः गमिष्यति। मंजुनाथः गमिष्यति। वेदावती
गमिष्यति वेदावती गमिष्यति अहं गमिष्यामि भवन्तः किं किं करिष्यन्ति वदन्तु अहं पत्रं लेखिष्यामि उत्तमम् अहं क्रीडां क्रीडिष्यामि अहं क्षीरं पास्यामि अहं क्षीरं पास्यामि उत्तमम् अहं ग्रन्थं पठिष्यामि अहं चित्रं द्रक्ष्यामि अहं चित्रं द्रक्ष्यामि अहं चित्रं द्रक्ष्यामि उत्तमम् अहं कार्यं करिष्यामि अहम् एकवचनं वदामि भवन्तः बहुवचनं वदन्तु अहं ग्रन्थं पठिष्यामि वयं ग्रन्थं पठिष्यामः अहं काव्यं लेखिष्यामि वयं काव्यं लेखिष्यामः अहं संस्कृतं ज्ञास्यामि वयं संस्कृतं ज्ञास्यामः अहं वस्त्रं नेष्यामि वयं वस्त्रं नेष्यामः गमिष्यति, पठिष्यति, करिष्यति, ये सब भविष्य कालार्थक क्रियापद है। उत्तिष्ठतु तस्य नाम यतीशः तस्य नाम किम् तस्य नाम यतीशः यतीश उपविशतु तस्य नाम यतीशः अहं संबोधनं करोमि यतीश उपविशतु वदामि यतीश उपविशतु यतीश उपविशतु अहम् एकं नाम वदामि भवन्तः तस्य संबोधनरूपं कृत्वा उपविशतु इति योजयन्तु तस्य नाम राजेन्द्रः राजेन्द्र उपविशतु तस्य नाम श्रीधरः श्रीधरः उपविशतु अंबिके उत्तिष्ठतु तस्याः नाम अंबिका अहं संबोधनं करोमि अंबिके उत्तिष्ठतु अंबिके उपविशतु अंबिका अंबिके उपविशतु किं वदन्ति अंबिके उपविशतु अनिता अनिते उपविशतु गते शोकं न कुर्वीत गते शोकं न कुर्वीत भविष्यं नैव चिन्तयेत् वर्तमानेषु कालेषु वर्तमानेषु कालेषु वर्तयन्ति विचक्षणाः गते शोकं न कुर्वीत भविष्यं नैव चिन्तयेत् वर्तमानेषु कालेषु वर्तयन्ति विचक्षणाः वर्तयन्ति विचक्षणाः वर्तयन्ति विचक्षणाः वर्तयन्ति विचक्षणाः वयम् इदानीं यत् सुभाषितं श्रुतवन्तः तस्य अर्थः एवम् अस्ति गते शोकं न कुर्वीत नाम गतविषये प्रवृत्तविषये दुःखं न करणीयं तथैव भविष्ये अपि स्वप्नः न द्रष्टव्यः भविष्ये एवं भविष्यति एवं करिष्यामि इति स्वप्नः अपि न द्रष्टव्यः दुःखमपि न करणीयं भूते यत् प्रवृत्तमस्ति पूर्वं यत् प्रवृत्तमस्ति तत्र दुःखमपि न करणीयम् अग्रे यद् भविष्यति तस्य स्वप्नः अपि न द्रष्टव्यः
वर्तमानकाले एव व्यवहरणीयम्, वर्तमानकाले एव स्थातव्यम्, तस्मिन् विषये एव यत् करणीयं यत् न करणीयं तद्विषये चिन्तनीयम्। एवं विचक्षणः नाम बुद्धिमान्, बुद्धिमन्तः एवं कुर्वन्ति। इसका तात्पर्य है जो बीत गया उसके लिए शोक नहीं करना चाहिए, जो होने वाला है उसके लिए चिंता करना भी व्यर्थ है। इसीलिए बुद्धिमान मनुष्य वर्तमान का ही चिंतन करके उसके अनुरूप कार्य करते हैं। काचित् वृद्धा आसीत्, तस्याः 4 पुत्राः आसन्। ते पुत्राः अतीव शूराः आसन्। माता वृद्धा सर्वदा अपि तान् मातृभूमेः विषये कथाः श्रावयति स्म। अतः ते सर्वे अपि राष्ट्रविषये अस्माकं देशविषये बहु श्रद्धालवः आसन्। एकदा देशस्य उपरि शत्रूणाम् आक्रमणं भवति। तदा सर्वस्मिन् गृहे अपि एकैकः युद्धार्थं गच्छति। तदा वृद्धा माता प्रथमपुत्रम् आह्वयति, तिलकं धारयति, भवान् युद्धार्थं गच्छतु इति वदति। अनन्तरं प्रथमः पुत्रः युद्धार्थं गच्छति, तत्र शौर्येण युद्धं करोति, किन्तु वीरस्वर्गं प्राप्नोति। तदा एषा वृद्धा माता प्रथमः पुत्रः मृतः इति वार्तां शृणोति। वृद्धा माता द्वितीयपुत्रम् आह्वयति, तमपि युद्धार्थं प्रेषयति। सः अपि शौर्येण युद्धं करोति, सः अपि वीरस्वर्गं प्राप्नोति। तदा वृद्धा माता तृतीयपुत्रम् आह्वयति। तृतीयपुत्रम् आलिङ्गति, प्रीत्या वदति, पुत्र भवानपि युद्धार्थं गच्छतु, देशस्य रक्षणं करोतु, अस्माकं देशस्य कर्तव्यम् अस्ति, अतः भवान् गच्छतु इति वदति। तृतीयः पुत्रः अपि युद्धार्थं गच्छति, वीरं स्वर्गं प्राप्नोति। तृतीयः पुत्रः अपि युद्धार्थं गतवान्। तत्र भीकरं युद्धं प्रवृत्तं। किञ्चित् दिनानन्तरं वार्ता आगता, तृतीयः पुत्रः अपि मृतः। तदा ग्रामस्थाः सर्वे अपि वृद्धायाः समीपम् आगतवन्तः। ते सर्वे वृद्धाम् उक्तवन्तः, मातः भवत्याः तृतीयः पुत्रः अपि रणरङ्गे मृतः अस्ति, अतः भवती चतुर्थं पुत्रं मा प्रेषयतु। भवत्याः अन्तिम समये सः भवत्याः रक्षणार्थं, भवत्याः कर्तव्यपालनार्थम् आवश्यकः अस्ति, अतः भवती चतुर्थं पुत्रं मा प्रेषयतु इति। तदा वृद्धा माता तेषां वचनं न शृणोति। वृद्धा माता चतुर्थं पुत्रम् आह्वयति, वीरतिलकं धारयति, वदति अपि, पुत्र भवान् गच्छतु, विजयं प्राप्य आगच्छतु, अस्माकं देशस्य रक्षणम् अस्माकं कर्तव्यम्, अतः भवान् गच्छतु इति चतुर्थपुत्रम् अपि प्रेषयति। एवं रणरङ्गे भीकरं युद्धं प्रवृत्तम्। अनन्तरं वार्ता आगच्छति, चतुर्थः पुत्रः अपि मृतः अस्ति। तदा मातुः नेत्रे अश्रूणि आगच्छति। तदा ग्रामस्य अधिकारी वृद्धायाः समीपम् आगच्छति। सः मातरं वदति,
भोः मातः, वयं पूर्वमेव उक्तवन्तः भवती चतुर्थं पुत्रं मा प्रेषयतु, किन्तु भवती न श्रुतवती, चतुर्थमपि पुत्रं प्रेषितवती। वयम् इदानीं किं कुर्मः? भवती इदानीं रोदनं करोति चेत् किं प्रयोजनम् इति पृच्छति। तदा माता वदति, भोः महाशय, मम चतुर्थः पुत्रः मृतः इति रोदनं नास्ति, दुःखं नास्ति। मम मातृभूमेः रक्षणम् अवश्यं करणीयम् इति इच्छा भवति, किन्तु देशस्य रक्षणार्थं प्रेषयितुं मम पञ्चमः पुत्रः नास्ति खलु इति दुःखं भवति। एवं अस्माकं देशस्य रक्षणाय कतिचन मातरः स्वपुत्राणां बलिदानं कृतवत्यः। अत एव इदानीमपि अस्माकं देशः सुरक्षितः अस्ति। धन्यवादः। नमो नमः। नमो नमः।